शोभितलिंगं दक्षयज्ञविनाशकलिंगं तत्प्रणमामि सदा शिवलिंगं शंभो शंकर नमः शिवाय सांब सदा शिव नमः शिवाय ओम नमः शिवाय लिंगं पंकजहार सुशोभितलिंगं संचितपापविनाशकलिंगं तत्प्रणमामि सदा शिवलिंगं शंभो शंकर नमः शिवाय साईवलिंगं तत्प्रणमामि सदा शिवलिंगं शंभो शंकर नमः शिवाय सांब सदा शिव नमः शिवाय पवित्रविनाशकलिंगं तत्प्रणमामि सदा शिवलिंगं शंभो शंकर नमः शिवाय ओम नमः शिवाय मंदाकिनी सलिल चिंतन चित्सिदाय नंदीश्वर प्रमदनाथ महेश्वराय मंदार मुख्य बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय नमो नमः ईशानाद्भास्य नमो निरायतेर्ताभ्यो नमोस्तुते మొత్తం పోతే కింద తర్వాత అది బట్టలు పెట్టేసాం చాలా పని చూస్తారు అవసరమైతే వాళ్ళ కడవ చేసి ఏం టెన్షన్ ప్రాంతగాయ దీర్ఘాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదా శివాయ శ్రీమన్మహాదేవాయ నమో నమః. హలో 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 భగవద్భవాయ నమోస్తుతే అది రావట్లేదు చూడు. దేవాభ్యో నమో నమస్తే నమోస్తే తర్వాత ఈశాద్వాస్యాభ్యో నమో నీలాయుధేభ్యో నమో నమః. రక్తం లంబోదరం దూర్పకర్ణకం రక్తవాసానుగమ్య జగత్కారణమచ్యుతం ఆవిర్భూతం సృష్ట్యాధో ప్రకృతే పురుషాత్పరా.
चंद्राय नमः चंद्रज्ञाय नमः पाशांशाय नमः गुणाय नमः गुणाय गुणात्मने नमः अनंत कल्याण गुणाय नमः विदुपराक्रमे नमः दूर्धोक्षाय नमः विगादे साक्षात् देवो वनस्पत्यर्वराय खल भूयदानः अंकय सर्वदेवानः लोकोयानंच पदे क्रियदानः श्री महादेवो नमो नमः हे पयामि चंगे हेलो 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 माइक टेस्ट सकारात्मकस्य नमो नमः देवाभ्यो नमो नमः राजाधिराजाय प्रथेसायिनः नमो वैमये श्रवणाय कुर्मः समेन कामान् कामकामाय वक्ष्य कामेश्वर वै श्रवणादात कुबेराय वै श्रवणाय महाराजाय नमः ओम दत्ब्रह्म ओम दद्वाय ओम ददात्मा ओम दत्सत्य ओम दत्सर्व ओम दत्पुरोत्तमः अन्तश्चरदिभूतेषु गुहायां विष्णुमूर्तिः सम्यक् वयस्कारस्तकुमिन्द्रस्तारत्रस्तां विष्णुस्तां प्रजापतिः संतदा प्रोज्योति वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् నమస్కారం చేసుకున్నయ్యా దేవాభ్యో నమో నమః ప్రదక్షిణం చేయండి కుడి చేతి మీదుగా యాని గానయ వాపానే జన్మాంతర్గతానియ తాని దాని వినస్సంది విలక్షణం వదేవదే పాపోహం పాపకర్మాహం పాపాత్మా పాప సంభవ రహిమాం కృపయా దేవ శరణాగత వత్సల అన్యదా శరణం నాస్తి త్వమేవ శరణం మమ రక్ష రక్ష కాశీ విశ్వేశ్వర వీరాంజనేయ స్వామినే నమో నమః అందరూ నమస్కారం చేసుకొని చెప్పండి అయ్యా మంత్రహీన క్రియాహీన భక్తిహీన గణాధిప పూజిత మయా దేవ పరిపూర్ణ షోపచార పూజయా చ భగవాన్ సర్వాత్మకః సర్వం శ్రీ కాశీ విశ్వేశ్వర స్వామి దేవత పాద లింగరాల విందార్పణమస్తు నమస్కారం కృత్వా స్యా నమో నమః అయ్యా అందరూ తాంబూలం హర హర మహాదేవ అక్షింతలు తీసుకొని ఆ భగవంతుడైనటువంటి ఆ గణపతిని ప్రార్థన చేసుకోండి. శ్రీ గురుభ్యో నమః గణాధిపతయే నమః. ఓం గణపతి హవామహే కవిం కవీనాం ఉపవిష్ణవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదేయాన శృణ్వన్నోతిభిర్దేవతాధనం. ఓం శ్రీ గణాధిపతయే నమః. ప్రార్థనాపూర్వక నమస్కారాన్ సమర్పయామి. దేవీం వాచమదనయంత దేవాస్తాం విశ్వవిద్యర్థి నిర్విఘ్న
समावाप्यर्थं गणाधिपति पूजां करिष्ये। ओम शांति शांति। ओम ओम पृथिव्याः मेरो पृष्ठविषे भूमो देवता सततं चत्तासने योगः अनन्तासनाय नमः। प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री चंड प्राणायामे योगः। प्राणायामం చేసుకోండి। ఓం భూః ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యందం సవితృవరేణ్యం మధ్వో దేవस्य धीमहि धियो यो नः प्रचोदयात्। मा भोज्योतिरसं ब्रह्म भूत्वा वस्तुनों सात् मम अनुकोटि उपतरुक्षेत्वारा परमेश्वर प्रीत्यर्थं स्वस्ति शोभनांग प्रीत्यर्थे समस्त देवता प्रीत्यर्थे शुभकृतनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे त्रयोदश्यायां स्थिरवासरे शनिवासरे शुभवासरे शुभनक्षत्र शुभयोग शुभकर्णयोगुणविशेषनिष्ठायां शुभतिथौ अन्तर्गुण अस्माकम् अनुकोटि सह कुटुम्बानां क्षेमस्थैर्यायुर्वैश्वर्याभिवृद्ध्यर्थं गोरखकुल गोत्रोद्भवस्य नरसिंह गुप्तनामधेयस्य धर्मपत्नी समेतस्य नागमणि नाम्नी सपुत्रायुष्यादिप्रीत्यर्थं विजय कुमार गुप्तनामधेयस्य तस्य पुत्रस्य अनुशम्मा नाम्नी माताः मौनिका टूर्स एंड ट्रैवल्स संस्था व्यापाराभिवृद्ध्यर्थं इक्ष्वाकुल गोत्रोद्भवस्य वेंकटे गुप्तनामधेयस्य धर्मपत्नी समेतस्य सुनीता नाम्नी सभातमस्य राहुल नामधेयस्य जयश्री नामधेयस्य विवेक नामधेयस्य सभा मित्रकुल गोत्रोद्भवस्य रमेश गुप्तनामधेयस्य धर्मपत्नी समेतस्य धनलक्ष्मी नाम्नी सपुत्रायुष्यादिप्रीत्यर्थं मित्रकुल गोत्रोद्भवस्य शशांक गुप्तनामधेयस्य धर्मपत्नी समेतस्य मौनिका नाम्नी सायंवेश नामधेयस्य सांबशिव नामधेयस्य सपुत्रायुष्य कलावतम्मा नामधेयस्य सपुत्रबान्धवस्य आयुष्याभिवृद्ध्यर्थं कर्णील गोत्रोद्भवस्य लक्ष्मय नामधेयस्य धर्मपत्नी समेतस्य आदम्मा नाम्नी श्रीनिवास नामधेयस्य धर्मपत्नी समेतस्य अलवेलु नाम्नी सभान्धवायुष्याभिवृद्ध्यर्थं मानसा नाम्नी संजय रामस्वामी नाम्नी सपुत्रायुष्य जशवंत गुप्त नामधेयस्य भवानी शंकर नामधेयस्य सपुत्रायुष्याभिवृद्ध्यर्थं చెప్పండి रायन गोत्रोद्भवस्य जंगय नामधेयस्य धर्मपत्नी समेतस्य राजेश्वरी नाम्नी सभा మీ అమ్మాయి పేరు मैत्री नामधेयस्य ऐश्वर्या नामधेयस्य रायन गोत्रोद्भवस्य विजय नामधेयस्य धर्मपत्नी समेतस्य मल्लाम्मा नाम्नी सभातमायुष्याभिवृद्ध्यर्थं रायन मनचंद्र गोत्रोद्भवस्य जंगम्मा नामधेयस्य वैष्णवी नामधेयस्य महेश्वरी नामधेयस्य शास्त्री नामधेयस्य सभातम అందరూ కూడా గ్రామ ప్రజలందరూ కూడా ఇక్కడ ఉన్న వాళ్ళందరూ కూడా చిన్న పెద్ద అనే భేదం లేకుండా మేము ఈ పేర్లు చదివితే మల్ల శివరాత్రి దాకా పేర్లు అయితే కనుక ఇప్పుడు కొంతవరకు చదివినాము మిగతా వాళ్ళు మమ అనుకోండి మీరందరూ కూడా దీంట్లో పాల్గొన్నట్టుగానే అన్ని కలుగుతాయి ఆ శివుడి అనుగ్రహం మీకు కూడా కలుగుతుంది श्री महागणाधिपति देवताभ्यो नमः मम अनुकोटि आयुष्याभिवृद्ध्यर्थं विधिः धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं सत्संतान सौभाग्याधिपति देवताभ्यो नमः कलशस्य विषये विष्णु कंठे रुद्र समास्थितः मूले तत्र स्थितो ब्रह्म मध्ये वरास्थितः कुक्षौ सागरः सर्वं ओम गणानान्वा गणपतिं हवामहे कविं कवीनामुपमिश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनश्वन्नोतिभिः अरग्निपुण्यसमेतस्य गणपतिम् आवाहयामि स्थापयामि पूजयामि भगवान् कोटि अभिमुखो भव सुप्रियतो भव सुप्रसन्नो भव श्री महागणाधिपति देवताभ्यो नमः पादहो पाद्यं समर्पयामि अस्थिरो अर्घ्यं समर्पयामि मुखाचमन्यं समर्पयामि उपचारिकेन स्नानं समर्पयामि आपोदिष्टामय भूहास्तानभूज्यदधातुना महिर्णायते योव शिवाय तरमोरसा तस्य भागे देहमावशतीर्वो मात्रः तस्मादारङ्गमावहापो यशिक्षाय निर्मलापो जने दातुनः स्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनं समर्पयामि
गणाधिपतिदेवताभ्यो नमः यज्ञोपवीतार्थं हरिद्रां समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतिये साजप्रस्थान आयुष्यमध्ये प्रतिमन्ये शुभ्रं यज्ञोपवीतं फलमस्तु तेजः गन्धद्वारान्तरा दर्शावतिष्ठाङ्गरीश्वरी सर्वभूतानां योपद्वयस्यं गन्धां समर्पयामि आयतने परायणे धूपारोहन्तु पुष्पिणीं हरिद्राचमटरेकानि समुद्रस्य गुहायने पुष्पाणि समर्पयामि श्रीगणाधिपतिदेवताभ्यो नमः ओम् यज्ञोपवीत हरिद्रा वस्त्रां समर्पयामि गणाधिपतिदेवताभ्यो नमः समस्त राजोपचारादित्यर्थमस्तु पुष्पैः पूजयामि शामन्तिकां प्रतिपकपाटलां च पूर्णागजाति करवीर देवप्रमाण रजामजाति कुसुमै शतवत्रैश्चकलहारे पुष्पाणि समर्पयामि ॐ सुमुखाय नमः सर्वेभ्यो सर्वेभ्यो श्रीमन्महादेवेभ्यः श्रीमहागणाधिपतिदेवताभ्यो नमः आनन्दकर्पूरनीराजनं समर्पयामि अग्रपुष्पं समर्पयामि ॐ सुमुखक्षैकदन्तस्य कपिलोगजगणनिकां लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः शूर्पकरुणैरम्बस्कन्धपूर्वजा मातूर इन्द्रस्य दर्शयामि गीतं श्रावयामि आन्दोलिकाम् आवाहयामि गजानारोहयामि अश्वानारोहयामि प्रधानारोहयामि राजोपचार भक्तोपचार शक्तोपचार पूजा भगवान श्री गणाधिपति देवता अर्पणमस्तु जय गजानन भगवान की जय रक्षाणार्थं रक्षाबंधन मुहूर्तो अस्तु येन मध्याभ्यां प्रतिष्ठतो रक्षाबंधन देवताभ्यो नमः नगरेण रक्षाबंधन देवताभ्यो नमः गन्धपुष्पमाल्याक्षदां समर्पयामि रक्षाबंधन देवताभ्यो नमः फलपुष्पाक्षदां समर्पयामि रक्षाबंधन देवताभ्यो नमः धूपदीपनैवेद्यां समर्पयामि रक्षाबंधन देवताभ्यः सुप्रियतो वरदो भवन्तु ॐ राजन्ना वरदा भवन्तु शान्तिरस्तु पुष्टिरस्तविघ्नमस्तायुष्यमस्तु आरोग्यमस्तु स्वस्तिः समृद्धिरस्तु धनकनकवस्तु आहारसम्प्राप्तिरस्तु येन बद्धो बली देवो दानवेन्द्रो महाबल बध्नामि दक्षिणहस्ते सूत्रबन्धनानि करिष्ये येन बद्धो बली देवो दानवेन्द्रो महाबल దేవుడి కదా ఆడవాళ్ళు మీరు కూడా కుడి చేతికే కట్టుకోండి అంటే ఉంచుకోవచ్చు ఎడమ చేతికి కట్టుకునేది కట్టేసేయండి అట్లే ఉంచుకోవచ్చు भूतस्य पत्रं लक्ष्मी कंकणं वरैर्वाहन्ति कल्याणमोदनं रक्षदोका सगरेण रक्षा रक्षादेवताभ्यो नमः भूतस्य पत्रं शुभलक्ष्मी कंकणं निशाचरो करोमि स्वैर्य वृद्धि कंकणं रक्षानुद्रेति कंकणं सगरेण रक्षाबन्धनं ओम महेभ्यो प्रतिरेजनायमं यज्ञनिवक्षतां विप्रतां भवभुलिमभि ओषधयस्वमदर्वे सोमेन सह वाकै यस्मै गुणोति ब्राह्मणं सम्राजन्वारयामसि आकलकेषु धावोपवित्रे पद्धतिवे वृत्तैवेज्ञेषु वर्धते इमं मे गङ्गे बृहस्पति प्रभूतात्तानो मञ्चन्तुमासः सहिरत्नादास्ये स्थिते सविताभगा सम्भागं सुत्रमेन हिरण्यरूपस्य हिरण्यसुन्द्रोपानपात्ये हिरण्यवर्णः हिरण्ययात् पर्योने विशिष्यरत्नधाता दध्यन्नमस्मै सुवासावृतीता घातौ श्रियां भवति नमोमासृता अत्र गायत्री सावित्री सरस्वती शान्तिपुष्टिकरीस्तथा आयान्तु शिवरात्रिमहोत्सवाङ्गप्रीत्यर्थे इति शिवपार्वती कल्याणोत्सव समये सर्वायुष्याभिप्रीत्यर्थं स्वस्ति पुनिः वाचनानि करिष्ये తండ్రిభ్యో మహాజనేభ్యో నమః తదాశ్ర ప్రార్థయంతే అవనీకృతజాతమండల కమలమాలుకముఖ సదృశమంజరే శిరస్సాధాయినే స్త్రీని విష్ణువిధాన చ తేన ఆయుక్రమాణేన పుణ్యః దీర్ఘమాయురస్తు శివాపః సంతు సంతు శివాపః సౌమనస్య వస్తు అందరూ కూడా అస్తు సౌమనస్యః అనుకోండి సౌమనస్య వస్తు అస్తు శ్రేయస్తు శ్రేయస్తు శ్రీరస్తు వర్షశత సంపూర్ణ వస్తు పునరవిభో బ్రాహ్మణే ధ్యమేవ
नक्षत्रादिरूपेभ्यः सर्वस्य माप्नोति सर्वं जयति ओम धर्माध्यप्रीत्यर्थमक्षणाप्तां वायुष्यमस्तु ताम्बूलानि पान्तु बहुदेव्यास्तु श्रीयशो विद्याविनयं नित्यं बहुपुत्रं जायन्यास्तु शतवायुष्मान्प्रीत्यर्थमस्तु भद्रेन्द्रमे विश्रयामदेव भद्रपक्षवेन्द्रः शिरैरङ्गेस्तु मात्रो देवीतं वायुः सर्गावक्षात् सल्लादरन्तात् सन्तोमा नाथदेवी घमायुः नमो नमो भवति जायमानाङ्गेतं भागं देवीभ्यः सर्वस्रगायक सवोदिति पुष्यमानुषा कामों दत्तु जीवसे दीर्घायुः वर्तते हृदय कीलायमं यमं विजो हर्यमे जातवे द्वैतवास्म दुखे हिरयाग्रहे अवतत्वस्यामशनो गुणं निर्मं गंगमं तमें संस्वस्ति स्वस्तिजा मेषा प्रजामाय धनजा स्वस्ति ओम मध्यमंकोटी सह कुटुंबानां ग्रामजनानां आयुरारोग्यैश्वर्या वृद्ध्यर्थं शिवकल्याणोत्सवान् प्रीत्यर्थे समस्त देवता सकल ध्यान श्रियं मे चित्ता भवन्तु कुर्वन्तु ओम शुक्रांगारं भूर्वास्वदा उदित समेतरांत रावतः प्रीत्यर्थं महावतः देवता पुरुषस्तु भवन्तु कुर्वन्तु ओम शान्तिरस्तु पुष्टिरस्तु भवन्तु कुर्वन्तु समुद्र ज्येष्ठा सचिवादि प्रीत्यर्थं अस्तु श्रीमहाज्ञानवत्य श्रुतिभ्यपावनः अग्नि श्रुति व्रत श्रुति विप्र श्रुति कैः विरोहतः येन देवावृत्तेन धनात्मा नमः तेन सहस्रनारेण पौमानं महात्मा प्राजापत्यमवित्तेन दुर्योध्यामधर्मयां येन ब्रह्मविदोमयां उदप्रमोदीमहि इन्द्रसुवेदा सह येनाध्यामविष्टदूं ब्राह्मणेषु अमृतमिदं येन देवावृत्तेन धनात्मा नमः तेन सहस्रनारेण पौमानं महात्मा प्राजापत्यमवित्तेन दुर्योध्यामधर्मयां तेन ब्रह्मविदोमयां उदप्रमोदीमहि इन्द्रसुवेदा सह मातु सोमस्वस्य वरुणोतमेत्या यमो राजापि पुराणो मोध्ये द्वारान्तु धातु अपवित्रपवित्रो वा सर्वावस्थानतो विवा यत्परेत्पुटविकाभ्यां समाख्या अभ्यन्तरश्रुतिः फलशुद्धिरस्तु भवन्तो ब्रुवन्तु फलशुद्धिरस्तु देवानां विवाहमहोत्सवान् प्रीत्यर्थे इति प्रार्थनशुद्धिरस्तु भवन्तो ब्रुवन्तु तत्संयोरा वणिमहे गातुं निज्ञाय यज्ञपदे दैवी स्वस्तिरुमानुषेभ्यः ऊर्ध्वञ्जनातु भेषजं शर्णो अस्मत्परीशं चतुष्पदी अष्टापदी नवपदी बभूषि सहस्राक्षर परमेव्यो मन्नो पुण्यावचन मन्त्रजपवचन परमेदैवन्यं तुभ्यमहं सम्प्रदते नमः स्वस्ति भवतो भवन्तु आयुष्मते स्वस्ति सर्वेभ्यः स्वस्ति भवतो कालिंगाख्ये विशेषजनितां प्राकृतं पद्मासनासनं इति हि रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्यां पूजयामि सूर्यग्रहादेवताभ्यो नमः सूर्यग्रहाराधने विनियोगः सूर्यग्रहं मध्ये उत्तराकारमण्डलं स्थापयामि पूजयामि पत्नीपुत्रपरिवारसमेतस्य धर्मफलप्रवेशेऽस्मिन्नविक्रमे सूर्यग्रहस्य ध्यानमावाहनं समर्पयामि मम कोटि अंतर्गुणा विमुखो भव सुप्रेतो भव सुप्रसन्नो भव चंद्रग्रहदेवताभ्यो नमः आत्रेयता प्रीत्यर्थं कविः चंद्रग्रहदेवता दृष्टपूजनः चतुष्पदी अष्टापदी नवपदी भमूषि सहस्राक्षर परमेव्योमन् चंद्रग्रहं साङ्गं सायुधं सवाहनं सशक्ति सपुत्र सपरिवार समेतस्य चंद्रग्रहम् आवाहयामि चंद्रग्रहं स्थापयामि पूजयामि चंद्रग्रह प्रसाद सिद्धिरस्तु मम कोटि आयुष्याभिवृद्धिरस्तु सूर्यग्रहस्य अग्ने दिग्भागे चंद्रग्रहं स्थापयामि पूजयामि अग्निर्मूर्धस्य मंत्रस्य अर्धरे ऋषिः निरूपा ऋषिः अंगारग्रहो देवता दुष्टपुच्छन्दः यजमानस्य अधिदेवता प्रतिदेवता सहित अंगारग्रह प्रसाद सिद्ध्यर्थे ओम अग्निर्मूर्धायामि मम कोटि यजमानस्य अग्निमुखो भव उद्बुद्धस्य मंत्रस्य नारायणो ऋषिः बुधग्रहो देवता दुष्टपुच्छन्दः यजमानस्य देवता प्रतिदेवता सहित बुधग्रह प्रसाद सिद्ध्यर्थे उद्बुद्धाग्ने प्रजा विषयेण निमुष्टतेन सुदेतेन पंचः पुनः करोति वितराय सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रवान् स भूमिं विश्वदोर्वात् चिष्टदिशाकुलं पत्नीपुत्रपरिवारसमेतस्य ग्रहमण्डलप्रदेशेऽस्मिन् बुधग्रहं ईशानदिग्भागे शनकां प्रीत्यर्था गुरुप्रदावता प्रीत्यर्थे पत्नीपुत्रादि प्रीत्यर्थे इति अधिदेवता प्रतिदेवता
सहित बुधग्रह प्रसादसिद्धिरस्तु यजमानस्य अभिमुखो भव बृहस्पतिग्रह बृहस्पत्यो देवता प्रीत्यर्थं बृहस्पतिग्रह कृष्णावतरणे योगः कृष्णपुरुषतः इति बृहस्पत्यो अर्हतामद्दीपति प्रमादिनेषु यद्धीवया वर्चता प्रजता तस्मं स्वदेविदिष्टम् ॐ शान्ति प्रीत्य ब्रह्मज्ञान प्रथम पुरस्तात् बीसीवं गौराण हैवत्तम् उपाष्टदेना स्मृतिन्योनिवर्षुभः ॐ इंद्रं विश्वतपरिमामः जनेभ्यो अस्माकामत्रिकेवलः ॐ पत्नीपुत्री परिवार समेतस्य ब्रह्मणप्रदेशेऽस्मिन् नगरे सूर्यग्रहस्य उत्तरदिग्भागे देवगुरुं प्रसादसिद्ध्यर्थेऽयोगः ॐ शुक्रान्त्यान्यज्योराजातान्यज्योरोर्हिवासिः विश्वाहिमाहि अविनोदवध्रन्ते पूषाणि हरितरस्तु ॐ भूर्भुवस्वः शुक्रग्रहम् आवाहयामि ॐ शुक्रग्रहादित्यर्थं मनमित्रं मनसुभापत्नी मैत्रीणां साख्याम प्रजदसामृतेस्तु ॐ इन्द्रमरुत्वम् इह पाहि सोमं मेघाशौर्यान्तमधीतस्य तप्ता प्रणीतिः सूरशर्मान्मग्रयासु जन्त्रे अद्य प्राग्विभागे इति शुक्रग्रहं स्थापयामि पूजयामि शमग्निरग्निश्च मन्त्रस्य लिमिडेवि ऋषिः शनेश्वरग्रहो देवता उष्णकच्छन्दः यजमानस्य अतिदेवता प्रत्यदेवता सहिता शनेश्वरग्रह प्रसादाराधने विनियोगः ॐ शमग्निरग्निविस्करन्नप्तः सूर्यः चं वातो वा परापस्थितः यमाय सोमा जुहुता यमाय गच्छत्या अग्निदूतं परकृतः क्षेत्रस्य मग्नामयं निजेन वजामसि गामस्मपोषयित्यानां नाम्नान दृश्यते ॐ प्रजापति तेनो नाम विश्वाजाता परिभवः कामास्ते जुनामास्ते तु सौम्याय प्रीति अधिदेवता सपत्नीपुत्र परिवार समेतस्य शनेश्वरग्रहम् अधिदेवता प्रत्यदेवता सहित सूर्यग्रहस्य पश्चिमदिग्भागे शनेश्वरग्रहं स्थापयामि पूजयामि मम कुण्डी यजमानस्य अभिमुखो भव कल्याणद्वैतमन्त्रस्य वामदेवो ऋषिः राहुग्रहो देवता पृष्ठपुच्छतः यजमानस्य देवता प्रत्यदेवता सहित राहुग्रहाराधने विनियोगः ॐ कयानचित्रा गोदावती सदाब्दसखः कयातिमिष्टाय स्वः ॐ भूर्भुवस्वः ॐ मयं गौर्षमिष्टायान्तरं बन्तरामिषरं चक्रायान्तस्तुतो राहुग्रहार्प्रीत्यर्थमस्तु नमो सर्पेभ्यो एके चे पृथिवी अन्तरिक्षे ये पृथिवी सर्पेभ्यो सपत्नीपुत्र परिवार समेतस्य ग्रहमण्डलप्रदेशेऽस्मिन् नगरे सूर्यग्रहस्य नैऋत्यदिग्भागे राहुग्रहं साङ्गं सायध समाहन पत्नीपुत्र परिवार समेतस्य स्थापयामि पूजयामि राहुग्रहप्रसादसिद्धिरस्तु केतुगणमन्येत्यमन्त्रस्य मधुच्छन्दऋषिः केतुगणदेवता गायत्री छन्दः अधिदेवता प्रतिदेवता सहित केतुगणदेवताराधने योगः ॐ केतुगणवन्न केतवेन भेषजाय कुबेराय वैश्रवणाय महाराजाय नमः ॐ प्रदक्षिणपदे पदे त्रिरात्रादिप्रीत्यर्थं ब्रह्मोत्सवाङ्गप्रीत्यर्थे इति मण्डपाराधनदेवता पूजाञ्च करिष्ये यो वैतां ब्रह्मणो वेदामृतेनामृताम्बुधे तस्मै ब्रह्म ब्रह्मा च आयुर्केति प्रजारुः भागं देवैर्यते यो वैदाप्रीत्यर्थमस्तु इंद्रश्रेष्ठाचार्यादेहि तन्दक्षस्य भगत्वं पोषां रयिनावदिष्टं तनुनां स्वात्मानं वाचा सुधिरत्वमिति सुधिरत्वमहं शतमानं भवति शतवनान्तं भवति शतमैश्वर्यं भवति शतमेधायुः श्री अन्नपूर्णार्पयत काशी विश्वेश्वरस्वामी शिवरात्रि महोत्सवार्थं प्रीत्यर्थे मण्डपः सर्वदेवताभ्यो नमः ध्यानमावाहनाय पूजां समर्पयामि ॐ शान्ति शान्तिः मंगलनीराजनदीपं दर्शयामि नमस्कारोमि
భాష నిలబడదా